देवीं शरणमहं प्रपद्ये सुतरसितवसे नमः अग्ने संवादयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ऊश्च पृथ्वी बहुलान पूर्वी भवादोकायतनयाय विश्वानि नो दुर्गः जातवेदस्सिन्धन्ननावादविराजकरिषि अग्ने अत्रिवन्मनसारुणानोऽस्माकं बोद्धिवितातनूनाम् पुरातितोन्धामानमुग्रमग्निनो वेव परमात् सदस्तात् सनः परिषदति दुर्गाणि विश्वाक्षामद्देवो अधिदुरिताद्यग्निः प्रत्योषमीढ्योद्धरेषु सनातभवतानुद्यश्च सत्सि स्वाञ्चार्ये धर्मं विप्रयस्वास्मभ्यं च सौभगमायजस्व विष्णुमीरानिषिक्तन्तरेन्द्रविष्णोरणसञ्चरेम माकस्य पृष्ठमपि संवसानो वैष्णवेल्लोकयमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् मन्यामिरतवज्रहाय करावरकृष्यति विश्वमानसको स्वाज्ञामुदासमार्यन्वया विरासहस्कृतेन सहसा सहस्वता मनदेवो मन्युरः दावरणो जातवेदा मन्युर्विजयेदेनानुशील्या पारिणो मन्यातपसा सजोषाः अभिमन्यातपसस्तवीयान् तपसा युजा विजयशत्रून् अमित्रः वृत्रः दस्युः च विश्वावसोऽन्याभरात्मन्नः त्वमिन्द्रा स्वयंभोर्भामो अभिमादिशाः विश्वदर्शनिः सहरिस्सः वानस्मास्वोजप्रतमासुधे अभागस्योऽस्मिन्नक्षत्वादृशस्य प्रजेतः तन्वार्मण्या प्रदत्येनाहं स्वातनोत्तरदेया सर्वदशान् दिशा